गोत्रस्थनामदेवस्य राजनालगोत्रोद्भवस्य श्रीमन्नारायणनामदेवस्य लक्ष्मीतिरुपतम्मानामदेवस्य पवन साईकृष्णनामदेवस्य भानुमहितानामदेवस्य तुप्पालगोत्रोद्भवस्य वेङ्कटरामकृष्णसाम्बशिवरावनामदेवस्य पद्मजानामदेवस्य रघुकुलगोत्रोद्भवस्य अमरलिङ्गेश्वररावनामदेवस्य नर्मदानामदेवस्य मुनिरत्नकैलासनामदेवस्य लिखितकृष्णनामदेवस्य कुटलगोत्रोद्भवस्य द्वारकानाथनामदेवस्य वसन्तानामदेवस्य दुर्गाभवानीनामदेवस्य यशस्विनीनामदेवस्य नारायणम्मानामदेवत्या पैडिबलगोत्रोद्भवस्य श्रीनिवासनामदेवस्य उषालक्ष्मीनामदेवस्य आत्रेयसगोत्रोद्भवस्य सुनीलकुमारनामदेवस्य लक्ष्मीकुसुमकुमारनामदेवस्य वेदश्रुतिनामदेवस्य पृथ्वी सत्यसाई मंजुनाथनामदेवस्य कंचर्लगोत्रोद्भवस्य वेङ्कटेश्वरनामदेवस्य साम्राज्यनामदेवस्य नागराजनामदेवस्य श्रीलक्ष्मीनामदेवस्य कुन्दरानामदेवस्य भार्गवशिवसायीनामदेवस्य कौण्डिल्यगोत्रोद्भवस्य श्रीनिवासरावनामदेवस्य श्रीदेवीनामदेवस्य मुरलीकृष्णनामदेवस्य मनोजकृष्णनामदेवस्य मिदनकुलगोत्रोद्भवस्य श्रीनिवासरावनामदेवस्य वेङ्कटशिवनागेश्वरीनामदेवस्य हेमाद्रिगुरुमणिकण्ठनामदेवस्य विष्णुप्रियानामदेवस्य हेल्नोळगोत्रोद्भवस्य कोटेश्वररावनामदेवस्य नागमल्लेश्वरीनामदेवस्य मणिकण्ठेश्वररावनामदेवस्य शिवा मार्बल्स् ग्रानैट्स् व्यापारावृद्ध्यर्थमात्रेयसगोत्रोद्भवस्य नागवेङ्कट साई साम्बशिवरावनामदेवस्य वेङ्कटसुमलतानामदेवस्य गुरुसाई नागजगन्नाथनामदेवस्य हिमजानामदेवस्य गिरिजाकुमारीनामदेवस्य फर्टिलैजर्स् व्यापाराभिवृद्ध्यर्थं सर्वदा आयुष्याभिवृद्ध्यर्थं मनःसङ्कल्पसिद्ध्यर्थं भवन्तो नमः